आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि
छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयम् करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयम् करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयम् करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयम् करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयम् करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयम् करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयम् करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयम् करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयम् करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयम् करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयम् करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयम् करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः
शुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्
सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि
कर्मवेशी नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेशि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेशि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेशि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेशि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेशि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेशि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेशि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेशि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेशि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेशि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेशि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेशि नैतच्छत्थत्वं मम भावयेथाः
क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्ता जननीं स्मरन्ति आपत्
सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छद्धत्वं मम भावयेथाः क्षुधातृशार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं
करोमि दुर्गे करुणार्णवेषु नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्का जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषु नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्का जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषु नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्का जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषु नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्का जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषु नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्का जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषु नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्का जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषु नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्का जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषु नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्का जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषु नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्का जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषु नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्का जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषु नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्का जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषु नैतच्छद्धत्वं मम भावयेथाः क्षुधात्रिशार्का जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषु
नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेषि नैतच्छत्थत्वं मम भावयेथाः क्षुधा तृषार्ता जननीं स्मरन्ति